श्री गुरुभ्यो नमः। ओम नमः पाणिनिकात्यायन पतंजलिभ्यो शब्द विद्या कर्तृभ्यो नमः गुरुभ्यो षष्भ्यो नमो नमः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभावे च वैयाकरण सिद्धांत कौमुदीयं विरच्यते इति। तत्र ढ्रलोपे पूर्वस्य दीर्घोणः इति सूत्रविषयकं व्याख्यानं यस्तनपाठे प्रवृत्तमासीत् पूर्णमपि जातम्। ततः परम् इदानीं तत्र विप्रतिषेधे परं कार्यम् इत्यारभ्य तस्य सूत्रस्य प्रसङ्गः कथमायाति इत्युक्ते मनस्सु रथः इत्यवस्थायां नाम मनोरथ इति रूपं साधनीयं वर्तते। तत्र मनस्सु रथः इत्यवस्थायां सशुषोरुः इति ऋत्वं क्रियते। ऋत्वकरणानन्तरं ऋत्वे कृते हसिच इति उत्वम् एवं उत्वं कर्तव्यं वस्तुतः। ततः आद्गुणः इत्यादिकम् उक्त्वा मनोरथ इत्यादिकं सेत्स्यति। परन्तु यदा ऋत्वं कर्तुं नाम ऋत्वं यदा क्रियते ऋत्वानन्तरम् उत्वं कर्तुं वयं यदा प्रवृत्तामहे तस्यामेव अवस्थायां मनरुरथः इति वर्तते। मनस्सु रथः सशुषोरुः इति मनरुरथः। तर्हि अस्याम् अवस्थायां हसिच इति उत्वमपि प्राप्नोति। अप्लुतादकारात् परत्वेन विद्यमानस्य रोः उत्वं हसिपरे इत्यर्थकेन सूत्रेण हसिच इति सूत्रेण उत्वं प्राप्नोति। रोरि इति सूत्रेण च रेफस्य लोपस्यात् रेफे परे इत्यर्थकेन रोरि इति सूत्रेण रेफलोपोऽपि प्राप्नोति इति तद् लिखति। मनसि रथः इत्यत्र ऋत्वे नाम सशुषोरुः इति ऋत्वे कृते हसिच इति उत्वे उत्वे इत्युक्ते उत्वे कर्तव्ये रोरि इति रेफलोपे च प्राप्ते किमत्र कर्तव्यं तदानीं लिखति विप्रतिषेधे परं कार्यम् इति। विप्रतिषेधे परं कार्यं तत्र रोरि इति भवति अष्टमाध्याये तृतीयपादे चतुर्दशतमं सूत्रम् एवं तत्तु भवति हसिच इति षष्ठाध्याये तत्र तस्य संख्या भवति हसिच इत्यस्य 61114 षष्ठाध्याये प्रथमपादे 14 एवं तर्हि 61114 इति सूत्रं भवति हसिच रोरि इति भवति 8314। तर्हि किमत्र कर्तव्यम् इत्युक्ते विप्रतिषेधे परं कार्यम् इति सूत्रमेकं वर्तते। विप्रतिषेधो नाम कः? विप्रतिषेधो नाम तुल्यबलविरोधः इति। कथमयम् अर्थः लब्धः इत्युक्ते विपूर्वकात् विप्रतिपूर्वकात् वि इति उपसर्गः वर्तते प्रति इति पूर्वकः प्रति इति उपसर्गोऽपि अस्ति इति उपसर्गद्वयपूर्वकात् शिधगत्तो इति धातुः। तत्र शिध इत्यस्मात् धातोः घञ् प्रत्ययः क्रियते तदानीम् उपसर्गबलात् विरोधार्थकः तत्र प्रतीयते। शिधुमाङ्गल्ये शिधुगत्याम् इत्यादिकम् अस्ति तथापि प्रकृते विप्रति इति एतद् उपसर्गद्वयं योज्यते चेत् विप्रतिषेधेन तुल्यबलम् उच्यते नाम तुल्यबलविरोधः उच्यते। विरोधः कुत्र भवति? तुल्यबलत्वे सत्येव विरोधः भवति इति लोके प्रसिद्धम्। नाम यदा द्वयोः परस्परं समबलं भवति तदानीमेव विरोधः इति वक्तुं शक्यते। न हि सिंहमशकयोः कुत्रचित् वैरं प्रसिद्धं। सिंहः वर्तते मशकश्च वर्तते अनयोः तुल्यबलत्वं नास्ति तस्मात् अनयोः वैरमेव नास्ति। विरोधः कुत्र?
अतः लोके प्रसिद्धमेव वर्तते किल तुल्यबलत्वे सत्येव विरोधः भवति। तर्हि समबलम् अस्ति चेत् विरोधस्य तत्र प्रतीतिः जायते नान्यथा इति कृत्वा प्रकृते कथं वर्णनीयम् इत्युक्ते हसि च इति सूत्रं रोरि इति सूत्रम् अनयोः तुल्यबलत्वं प्रदर्शनीयम्। तुल्यबलत्वं कदा इत्युक्ते तदेव उच्यते क्वचिल्लब्धावकाशयोः चरितार्थयोः अन्यत्र चरितार्थयोः द्वयोः सूत्रयोः कस्मिंश्चित् एकस्मिन् लक्ष्ये युगपत् प्रवृत्ति संभवः तुल्यबलविरोधः इत्युच्यते। महोदय आम् किं सूत्रं भोः? विप्रतिषेधे परं कार्यं भोः। एवं नाम यत्र त्यक्तं ततः अग्रे। एवं भोः। क्वचिल्लब्धावकाशयोः अन्यत्र चरितार्थयोः इत्यर्थः। यदा सूत्रद्वयमत्र प्रकृते यद्वर्तते हसि च रोरि इति अनयोः अन्यत्र कुत्रचित् अवकाशः वर्तते, परन्तु युगपत् एकस्मिन् नाम एकस्मिन्नेव समये एकस्मिन् लक्ष्ये प्रवृत्तिम् अर्हतः यदा तदानीं तुल्यबलविरोधः इति वक्तुं शक्यते। तदानीं तावत् यदा यत्परं भवति तस्य कार्यं कर्तव्यम् इति सूत्रस्य अर्थः। विप्रतिषेधे यत्परं तत् कार्यं तत् कर्तव्यम् इति तस्य प्रवृत्तिः कार्या। तर्हि प्रकृते पश्यन्तु किमित्युक्ते हसि च इति सूत्रं यद्वर्तते आम् भवतां ध्वनिः स्पष्टतया नागच्छति। आचार्य वदन्तु। हसि च इति अध्याये आम् आचार्य हसि च इति तस्य आडियो अनऑडिबल भवति भोः। भवतां तत्र आडियो ईषदपि सम्यक् न श्रूयते। हसि च इति षष्ठ अध्याये सत्यं रोरि इति अष्टम अध्याये सत्यं तत्र पूर्वत्र असिद्धं न प्राप्नोति किल तदेव परं तद् वक्ष्यते। एतावता तावत्पर्यन्तं न गतं भवद्भिः यदुच्यते तत् सम्यगेव। अत एव पूर्वत्र सिद्धे नास्ति विप्रतिषेधो अभावात् उत्तरस्य इति पङ्क्तिः वर्तते मनोरमायां। नाम पूर्वत्र सिद्धे नास्ति विप्रतिषेधो अभावात् उत्तरस्य। यदि सपादसप्ताध्यायस्थं सूत्रं त्रिपादीस्थं सूत्रं च युगपद् यदि कुत्रचित् प्रवृत्तिमर्हतश्चेत् तत्र उत्तरं यद्वर्तते उत्तरं सूत्रं नाम त्रिपाद्यां वर्तमानं सूत्रं ततः सिद्धमस्ति किल, तर्हि तस्य विप्रतिषेधः एव वक्तुं न शक्यते। भवताम् अभिप्रायः मया ज्ञातः। तत्सर्वं पूर्वत्र असिद्ध सूत्र प्राप्तिः तदहं प्रतिपादयिष्यामि, चिन्ता मास्तु। तत्र भवतां यतोहि भवतां ध्वनिः स्पष्टतया न ज्ञायते, मया भवतः तदुच्यते वक्ष्यामि, डोण्ट् वरी। म्यूट् कुर्वन्तु कृपया। एवञ्च एतावता का स्थितिर्वर्तते, म्यूट् क्रियतां लक्ष्मण। एवञ्च शिवो वन्द्यः इत्यत्र हसि च इति प्रवृत्तिमर्हति, तत्र तस्य अवकाशः वर्तते। पुनारमते इत्यत्र रोरि इत्यस्य अवकाशः वर्तते इति अन्यत्र सावकाशयोः अन्यत्र चरितार्थयोः
एवं म्यूट् कृतवान्। कृपया म्यूट् क्रियताम्, अहं सर्वं कथयामि श्रीमन्। भवतां ध्वनिः एव स्पष्टं नास्ति, अद्य भवतां नेट्वर्क् प्राब्लम् वर्तते। एवञ्च अन्यत्र सावकाशयोः लब्धावकाशयोः चरितार्थयोः इत्यर्थः सूत्रयोः यदा एकस्मिन् लक्ष्ये युगपत् प्राप्तिः तदानीं तुल्यबलविरोधः उच्यते। तस्मिन् समये यत् परं वर्तते तत्कार्यम् इति विप्रतिषेधे परं कार्यम् इति अस्ति। तर्हि हसिच इति उत्वं यद्यपि तत्र कर्तव्यं, मनस्सुरथ इत्यत्र मनरुरथ इत्यवस्थायां नाम ऋत्वे कृते उत्वम् इदानीं विधेयं, परन्तु उत्वे कर्तव्ये रोरि इति प्राप्नोति इति रेफलोपे प्राप्ते इत्येव ग्रन्थकारेण उक्तं। रेफलोपे प्राप्ते पूर्वत्रासिद्धम् इति, पूर्वत्रासिद्धम् इति, पूर्वत्रासिद्धम् इति आगत्य कथयति किम् इति, रोरि इत्यस्य असिद्धत्वात् उत्वमेव भविष्यति इति। एतद् लौकिकन्यायेनापि किञ्चित् देवदत्तहन्तृहतन्यायः एकः वर्तते, तेनापि न्यायेन अत्र समाददति ग्रन्थकाराः नाम व्याख्यातारः तद्रीत्यापि वर्णयन्ति। किम् इत्युक्ते देवदत्तं हन्तुम् उद्युक्तः यः वर्तते तस्य हनने देवदत्तस्य उन्मेषः भवितुम् अर्हति। देवदत्तस्य हन्तरि हते तु देवदत्तस्य पुनरुन्मज्जनं न भवति इति लौकिकन्यायस्वरूपम्। देवदत्तः वर्तते, तं यः मारितवान् तस्य अस्माभिः हननं क्रियते चेत्, एवं देवदत्तस्य हन्ता यः वर्तते तर्हि तस्य देवदत्तस्य हन्तरि हते देवदत्तस्य पुनरुन्मज्जनं न भवति। परन्तु देवदत्तं हन्तुम् उद्युक्तः तत् समकाले एव यः देवदत्तं हन्तुम् उद्युक्तः तं यदि अपरः मारयति तदानीं देवदत्तस्य उन्मेषः अस्ति किल इतिवत् अत्र व्याख्येयं भवति। रोरि इति सूत्रम् आगत्य तस्य बाधकतां प्रदर्शयति। एवं हसिज इत्यस्य तस्मिन्नेव समये पूर्वत्र सिद्धम् इत्यनेन रोरि इत्यस्य बाधः उच्यते। भोः भवतः कार्यमत्र नास्ति, तूष्णीं स्थीयताम्, अतः उत्वमेव तस्य असिद्धत्वात् इति वर्तते। एवं अतः देवदत्तहन्तृहतन्यायस्य प्रसक्तिः अत्र प्रदर्शनीया चेत् देवदत्तस्य हन्तरि हते देवदत्तस्य पुनरुन्मज्जनं न भवति, परन्तु देवदत्तस्य हन्तरि नाम देवदत्तस्य यः हन्ता तत्र तत्समानकाले हन्तरि हते हन्तृहन्तरि हतत्वारोपः सुतरां नोन्मेषः इति वर्तते। परन्तु देवदत्तं हन्तुमुद्युक्तं हरणे तु देवदत्तस्य पुनरुन्मेषः इति कृत्वा प्रकृते तद्रीत्या अस्माभिः न्यायस्य अर्थः वर्णनीयः। अनेन अन्यदपि एकं सूचितं, शास्त्रासिद्धत्वपक्षः सूचितः। कार्यासिद्धत्वपक्षापेक्षया शास्त्रासिद्धत्वपक्षः अत्र सूचितः, शास्त्रमसिद्धं भवति इति। अन्यथा आदौ यथा तत्र उक्तं किल, देवदत्तः हतः तस्य हननं पुनः कुर्मः, किं सिद्ध्यति, देवदत्तस्य जीवनं तु न लभ्यते। तद्वत् यदि रोरि इति सूत्रेण एकवारं रेफलोपः कृतः अनन्तरम् उच्यते रोरि इति अत्र न प्रवर्तते, असिद्धमस्ति, प्रवृत्तिं नार्हति, तर्हि तत्र पुनः रेफः लभ्यते वा? न लभ्यते। तर्हि उत्वं कस्य स्थाने करिष्यते? अतः शास्त्रासिद्धत्वपक्षः उच्यते। तेन रोरि इति शास्त्रमसिद्धमस्ति, तस्य प्रवृत्तिरेव अत्र प्रकृते नास्ति, अतः आदौ उत्वमेव भवति इति। अत एव मनोरमायामपि तदेव उक्तं, पूर्वत्रासिद्धे नास्ति विप्रतिषेधः अभावादुत्तरस्य इति प्रकृतप्रसङ्गे उक्तं। यदि त्रिपाद्यां किञ्चित् शास्त्रं वर्तते, नाम सपादसप्ताध्यायं किञ्चित् शास्त्रं वर्तते, तत्र यदि विप्रतिषेधः तादृशरीत्या प्राप्नोति चेत् विप्रतिषेधे परं कार्यमिति तत्र प्रवृत्तिं नार्हति। कुतः? अभावादुत्तरस्य। उत्तरशास्त्रं यद्वर्तते त्रिपाद्यां वर्तमानं तत्तु नास्ति एव किल तद्दृष्ट्या। पूर्वत्रासिद्धम् इत्यनेन उक्तं, पूर्वं प्रति परमसिद्धं, सपादसप्ताध्यायं प्रति त्रिपादी असिद्धा।
उक्तमेव। अतः तस्मात् विप्रतिषेधस्य उदाहरणमिदं न भवति। तत्तु वृक्षेभ्यः वृक्षाभ्याम् इत्यादिषु तस्य तत्र प्रवर्तते। अतः तत्तु उदाहरणं तत्र वृक्षेभ्यः वृक्षाभ्याम् इति उदाहरणं तस्य भवति विप्रतिषेधे परं कार्यं। प्रकृते अस्य सूत्रस्य सञ्चारः एवं वर्तते। तर्हि आहत्य किं जातं? रोरी इति असिद्धत्वात् उत्वमेव भवति। एवं तर्हि मनसुरथः मनरुरथः मनऊरथः इति वर्तते। आद्गुणः इति गुणः क्रियते मनोरथः इति मनोरथ इति सिद्ध्यति। एवं तद्रीत्या वर्तते इति रूपं जातं। प्रसङ्गात् यद् मया उक्तं नाम वृक्षाभ्यां वृक्षेभ्यः इत्यत्र कथं स्थितिरित्युक्ते वृक्षभ्यस् वृक्षभ्याम् इति वर्तते। तत्र वृक्षभ्यस् नाम वृक्षभ्याम् इति वर्तते, वृक्षभ्यस् इति वर्तते। तर्हि अत्र पश्यन्तु वृक्षेभ्यः इत्यत्र किं कर्तव्यम्? एवं यतोहि वृक्षाभ्याम् इति रूपमस्ति, वृक्षेभ्यः इति वर्तते, तत्र सुपिच इत्यपि प्राप्नोति, बहुवचने झल्येत् इत्यपि प्राप्नोति। सुपिच इत्यस्य चारितार्थ्यं कुत्र? वृक्षाय इत्यादिषु। बहुवचने झल्येत् इति तु वृक्षेषु इत्यादिषु एत्वं सम्पादयति। एवं अत्र तु उभयमपि प्राप्नोति। तर्हि तत्र परं यद् वर्तते बहुवचने झल्येत् तत् कर्तव्यं तेन वृक्षेभ्यः इति सिद्ध्यति इति तत्र उदाहरणं भवति इति भवतां केवलं तत्र ज्ञानाय उच्यते। अतः प्रकृते तु विप्रतिषेधसूत्रस्य सञ्चारः यः कृतः तस्य एतावानेव अर्थः शास्त्रासिद्धत्वपक्षः सूचनीयः ग्रन्थकारेण इति मत्वा अत्र आनीतम्। अन्यथा पूर्वोत्तरासिद्धे विप्रतिषेधः नास्ति अभावात् उत्तरस्य इति कथनेनैव तत्र उत्वस्य प्रसक्तिरेव न भवति। तत्र रोरी इति रेफलोपस्य प्रसक्तिरेव न भवति इति रोरी इत्यस्य असिद्धत्वात् उत्वमेव आदौ प्रवर्तते इति। एवं इति कृत्वा मनोरथ इति रूपं सिद्ध्यति। ततः वर्तते एतत्तदोः सुलोपः अकोः अनैः समासे हलि इति। तत्र एतत्तदोः इति यद् वर्तते एतच्च तच्च वस्तुतः यदा तत्र तद्यदादीनां मिथः सहोक्तो यत्परं तच्छिष्यते इति वर्तते। एष च स च इति तौ इति वक्तव्यम्। एकशेषः यदा भवति नाम त्यदादीनां मिथः सहोक्तौ यत्परं तच्छिष्यते इत्यादि न्यायेन। तर्हि अत्र एतत्तदोः इति कथम् इत्युक्ते शब्दस्वरूपम् आश्रित्य एतत्तदोः इति वर्तते। एतच्च तच्च एतत्तदौ तयोः एतत्तदोः इत्यादि रीत्या अत्र वक्तव्यम्। अतः अत्र त्यदाद्यत्वम् अनन्तरं एकोद्भवः इति एकशेषः यः वर्तते तत्सर्वं न भवति। तत्तु आर्ष्यः इति उक्तं। तेन किं ज्ञातमत्र वैकल्पिक अतिदेशः क्रियते प्रकृतिवदानुकरणम् इति। नाम त्यदादीनामः इत्यस्य अनन्तरम् एकशेषस्य च प्रकृते सौत्रत्वात् प्रसक्तिः नास्ति इति। तेन एतत्तदोः इति एतदिति शब्दः तद्दिति शब्दः तयोः सुलोपः इति। सुलोपः इति यद्वर्तते तत्रापि सु इति लुप्तषष्ठीकं पदं। तत्र लुप्तषष्ठीकं पदं किं भवति इति कल्याणी मैडम पृष्टवती आसीत् परह्यः। यत्र षष्ठी लुप्ता वर्तते नाम षष्ठी तत्र न दृश्यते, नाम सोर्लोपः सुलोपः इति नास्ति, सु इति लुप्तषष्ठीकं पदम् इति एतत्तदोः इत्यत्र अन्वेति। अतः एतत्तदोः सकारस्य एवं षष्ठीसमासः तत्र नास्ति, सोर्लोपः सुलोपः इति तद्रीत्या नास्ति। अतः एतत्तदोः यः सुः तस्य लोपः स्यात् हलि न तु नैः समासे इति। यतोहि तत्र समासः एव न भवति इत्युक्तं। असामर्थ्यात् तत्र समासः न भवति इति। तर्हि तत्र एतत्तदोः वृत्तौ अपि तथा लिखितं किल। नाम अककार अनन्तरम् अकोः इति वर्तते।
अकोः इत्यत्रापि कथमस्ति अविद्यमानः ककारः यस्य अविद्यमानः ककारः ययोः सॉरी एतत्तदोः इति द्विवचनं किल अतः अविद्यमानः ककारः ययोः तौ अकौ तयोः अकोः इति वर्तते एवं तस्मात् अककारयोः इति ककारः ययोः नास्ति कयोः एतत्तदोः इति तर्हि अककारयोः एतत्तदोः यः सुः सुप्रत्ययः तस्य लोपः स्यात् हलि हलि इत्युक्तं न तु नै समासे तत्र अनै समासे इत्यस्ति किल तत्र अनै समासे इत्यत्र पर्युदासः नैव आश्रीयते पर्युदासः आश्रीयते चेत् किं भवति नै समास सदृशे समासे एव इति तद्रीत्या अर्थः स्यात् यथा अब्राह्मण इत्युक्ते ब्राह्मण सदृश ब्राह्मण भिन्नः ब्राह्मण सदृशः नैव युक्तं सदृशादि तथा ह्यर्थावगति इति एका परिभाषा वर्तते तस्य अत्र प्रसक्ति नाम विवेचनं न क्रियते तर्हि यत्र पर्युदासः नैव आश्रीयते महोदय नै समासे तु न भवति आम् पर्युदासः नाम एतत् सर्वं पूर्वं वर्णितं भोः प्रसज्यप्रतिषेधनामकः अनन्तरं प्रसज्यप्रतिषेधः पर्युदास इत्यनयोः भेदः मया अनचिच इति सूत्रप्रसङ्गे हलि तत्र अनचिच इत्यासीत् किल न अचि अनचि इत्युक्ते लाघवाद् हलि इति वक्तुं शक्यते इति तत्र प्रतिपादितम् स्मर्यते वा आमाम् तत्र अज्भिन्नः इत्युक्ते हल् भवति तर्हि हलि इत्येव कुतो न वदति सूत्रकारः लाघवात् तथा वक्तुम् अतः तत्र प्रसज्यप्रतिषेधः नास्ति इति तत्र मया भेदोऽपि उक्तः आसीत् यत्र उत्तरपदेन नये तत्र तु पर्युदासः एवं प्रसज्यप्रतिषेधो हि क्रियया सह यत्र नै इति काचित् कारिका प्रसिद्धः कारिका वर्तते प्रसज्यप्रतिषेधो हि क्रियया सह यत्र नै अनन्तरं पर्युदासः स विज्ञेयः यत्र उत्तरपदेन नै इति तत्र प्रतिपादितं सर्वम् अतः यदा उत्तरपदेन साकं नयः अन्वयः भवति तदानीं तु पर्युदासः इति वक्तव्यः यदा क्रियायाम् अन्वयः भवति क्रिया सह अन्वयः भवति नयः तदानीं तु प्रसज्यप्रतिषेधो वक्तव्यः तद्वत् अत्र प्रकृते नै समासे तु न भवति इत्युक्तम् लोपः हलि लोपः भवति नै समासे तु न भवति अतः नै समासे न भवति इति नयः अन्वयः भवति इति भवनक्रियायां वर्तते तस्मात् प्रसज्यप्रतिषेधः अनै समासे भवति इति उच्यते चेत् अनै समासे इत्यत्र नै समासे इत्यत्र तस्य अन्वयः उत्तरपदेन भवति इति हेतोः तत्र पर्युदासः भवति परन्तु प्रकृते प्रसज्यप्रतिषेधो वर्तते इति अवगतम् अवगतं भोः तर्हि एतत्तदोः सुलोपः अकोः अनैः समासे हलि इति वर्तते किल तर्हि एतत्तदोः सुलोपः अकः अनैः समासे हलि इति एवं रूपेण विच्छेदः आसीत् तस्य एकैकस्य अस्माभिः उक्तमपि तत्र यदा प्रत्युदाहरणम् उच्यते तदानीम् एकैकस्य पदस्य इतोपि स्पष्टतया प्रतीतिः भवतां तत्र भविष्यति एवं पश्यन्तु एष विष्णुः इति वर्तते अत्र एषः इति रूपं भवति खलु एतत् शब्दस्य पुल्लिङ्गे तत्र एषस् इति वर्तते तत्र एषस् विष्णुः सस् शम्भुः इति नाम त्यदाद्यत्वम् इत्यादिकं सर्वं कृत्वा यदा एषस् विष्णुः सस् शम्भुः इति यदा भवति तदानीम् एतत् इति सम्बद्ध एतत् इत्यस्य यः सकारः एतत् शब्दात् यः सुप्रत्ययः कृतः तस्य लोपः तच्छब्दात् यः सुप्रत्ययः कृतः तस्य लोपः इति अककारयोः इत्युक्तम्
अत्र अकोः इति किं पृच्छति तत्र एषस्य विष्णु सस् शम्भुः इति वर्तते तत्र सकारस्य लोपः इदानीं नाम सुप्रत्ययस्य लोपः क्रियते प्रकृतसूत्रेण यतोहि परत्वेन हल्वर्णः विष्णुः इत्यत्र वकारः शम्भुः इत्यत्र शकारः वर्तते इति कृत्वा हलि परकत्वेन हल्परकत्वेन तत्र लोपः विधीयते एष विष्णुः सशम्भुः इति अकोः किम् एवम् अकोः किम् इति तत्र अकोः इत्यत्र कथम् अस्माभिः व्याख्यातम् अविद्यमानः ककारः ययोः एवं किल अविद्यमानः ककारः ययोः तौ अकौ तयोः अककारयोः इति तयोः अकोः इति एवञ्च अकोः इत्युक्ते अककारयोः इति नाम यत्र कप्रत्ययः येषां क इत्युक्ते कीदृशः अकच् इत्यर्थः तत्र कथयति अतः अकोः किम् एष को रुद्रः तत्र एष को रुद्रः इत्यत्र एतदिति शब्दः वर्तते एवं तत्र यदा एतदिति शब्दात् सककारकः अयं शब्दः नाम मध्ये अकच् प्रविष्टः कथम् एष को रुद्रः इत्यत्र अव्ययसर्वनाम्नाम् अकच् प्राक्टेः इति अकच् मध्ये प्रविष्टः अतः तन्मध्यपतितस्तद्ग्रहणेन गृह्यते इति न्यायेन एतकत् शब्दोऽपि नाम यः अकच् मध्ये प्रविष्टः एतत् शब्द मध्ये प्रविष्टः तच्छब्दत्वेनैव गृह्यते इत्युक्ते एतत् शब्दत्वेनैव गृह्यते इति कृत्वा एतकत् शब्दोऽपि एतत् शब्द एव इति तर्हि तत्रापि सुविभक्ति इत्यादिकं सर्वम् आनीय त्यदाद्यत्वं सर्वं क्रियते एषक इति जायते एवं तर्हि इदानीम् एषकस् इति वर्तते एषकस् रुद्रः तर्हि एषकस्य रुद्रः यदि अककारयोः एतत्तदोः इति यदि नोच्यते तर्हि किं स्यात् प्रकृतेऽपि अयम् एतत् शब्द एव सककारकोऽपि एतत् शब्द एव अतः सककारकस्य तु सु इत्यस्य लोपः न भवति अककारकस्यैव भवति अयं तु सककारकः भवति इति कृत्वा अत्र वार्यते एष को रुद्रः इति एवमेव सको रुद्रः इत्यपि उदाहरणं प्रत्युदाहरणं सको रुद्रः यथा स शम्भुः इत्युक्तं किल तर्हि सकः शम्भुः इति उच्यते सकः शम्भुः सको रुद्रः इति तत्रापि सु इत्यस्य लोपः न भवति सककारकत्वात् अककारकः नास्ति इति तत्र वस्तुतः उच्यते तद् मया पूर्वमेव प्रतिपादितं यदि कश्चित् एवं कथयति भोः एतत् तदोः इति वर्तते किल एतत् शब्दः भिन्नः एतकत् शब्दः भिन्नः तर्हि कथम् उच्यते एतत् शब्दः भिन्नः एतकत् शब्दः भिन्नः नाम अकच् प्रत्ययः क्रियते तर्हि भिन्न एव शब्दः भवति अनेन तस्य ग्रहणं कथम् एतत् शब्दत्वेन तर्हि तस्माद् इदमेव ज्ञापकं भवति व्यर्थीभूय नाम यदि प्राप्तिरेव नास्ति तर्हि प्राप्तेः अभावे प्रतिषेधः किमर्थः वक्तव्यः प्राप्तिपूर्वको हि निषेधः तर्हि यदि एतकद् शब्दः भिन्न एव भवति तत्र प्राप्तिरेव नास्ति चेत् अकोः इति किमर्थं वक्तव्यं पाणिनिना अतः एतदेव व्यर्थीभूय ज्ञापयति तन्मध्यपतितस्तद्ग्रहणेन गृह्यते इति परिभाषां ज्ञापयति तत्र इदमेव ज्ञापकं भवति किं परिभाषा भोः तन्मध्यपतितस्तद्ग्रहणेन गृह्यते इति एतत् शब्द मध्ये पतितः अकच् एवं सः अकच् यदा तत्र मिलति तदानीम् एतकद् इति भवति तर्हि एतकत् शब्दोऽपि एतत् शब्दत्वेनैव गृह्यते इति तस्य न्यायस्य अथवा परिभाषायाः अर्थः एवं तन्मध्यपतितः तद्ग्रहणेन गृह्यते लोके यदि वक्तव्यं चेत् 10 जनाः दुष्टाः सन्ति 10 चौराः वर्तन्ते एवं 10 चोराः कुत्रचित् उपविष्टाः तत्र कश्चन मध्ये एकः सज्जनः वर्तते पुलिस् आगच्छति चेत् 11 जनान् गृहीत्वा गच्छति किल तन्मध्यपतित्वात् सः कथयति मया किमपि न चोरितं तर्हि किमर्थं मध्ये उपविष्टः अनन्तरं तस्य चिन्त्यते तेन कृतं वा न वा इति अन्यः विषयः आदौ तु ग्रहणं भवति किल अवगतं तदानीम् आदौ यदा ग्रहणं भवति तस्य
प्रथमदृष्ट्या तर्हि निषेधः वक्तव्यः केनचित् आगत्य अयं सज्जनः भवति भोः एवं तदानीं कोर्ट् मध्ये कश्चन गत्वा तत्र एविडेन्स् इत्यादिकं प्रस्तौति प्रमाणम् अयं तु सज्जनः भवति अयं भिन्नः भवति अस्य ग्रहणं न कर्तव्यं परन्तु तन्मध्यपतितत्वात् गृह्यते अस्माभिः इति पुलिस् जनाः कथयन्ति तदानीम् उच्यते तर्हि निषेधः अपेक्षते तद्वत् प्रकृतसूत्रे अकोः इति निषेधः नाम इति प्रतिषेधवचनं व्यर्थीभूय ज्ञापयति तन्मध्यपतितस्तद्ग्रहणेन गृह्यते इति एवम् अस्तु तर्हि अनैः समासे किम् असः शिवः इति अनैः समासे किमित्युक्ते असः शिवः इति नैः समासः अत्र वर्तते नैः समासे तु न भवति इत्युक्तम् तर्हि असः शिवः न सः असः इति वर्तते अत्र प्रकृते तच्छब्द एव अककारकः एव अकजपि नास्ति परन्तु नैः समासः वर्तते न सः असः इति असः शिवः तर्हि तत्र असः शिवः इत्यत्र असस् शिव इति वर्तते सकारलोपः यदि अनैः समासे इति नोच्यते चेत् हल्परकत्वं तु अस्ति अवश्यं तत्र लोपः स्यात् तद्वारणाय अनैः समासे इति चरितार्थम् एवम् इत्युच्यते तत्र विसर्जनीयस्य सः इति यदा सत्वं भवति श्चुत्वम् अनन्तरं क्रियते असः शिवः इति रूपम् अनन्तरं हलि किम् तर्हि हलि इति किमर्थं सूत्रे इति पृच्छ्यते एतत्तदोः सुलोभः अको अनैः समासे इति मात्रम् उच्यताम् इत्युक्ते एषोऽत्र सर्वत्रापि प्रसक्तिः भवेत् हलि वा अचि वा अतः एषः अत्र इत्यस्याम् अवस्थायां पश्यन्तु यदि हलि इति नास्ति तर्हि एष इति शब्दः एतत् शब्दः एव तत्र सुप्रत्ययः तत्सम्बद्धतया अत्र विहितः अककारकः अयम् एष शब्दः एवं नाम एतत् शब्दः अककारकः अकज नास्ति अनैः समासे इत्युक्ते नैः समासोऽपि नास्ति महोदय तर्हि अत्र लोपः स्यात् एषः अत्र इत्यत्रापि तस्मात् तद्वारणाय हलि इति वक्तव्यम् प्रकृते अज् वर्तते परत्वेन उच्यतां रङ्गप्रियञ्जे अगच्छति प्रत्ययः वा प्रत्याहारः वा अकच् इति प्रत्ययः भोः अव्यये सर्वनामगच् प्राक्तेः अयं विषयः यदि स्मरन्ति अदसोमात् इत्यत्रापि उक्तमासीत् अमुके अत्र इति एवं भोः एवं असति माद्ग्रहणे तस्मिन् प्रसङ्गे उक्तं किल एतत् सर्वम् आं भोः एकारोप्यत्र अनुवर्तेत तत्र अयं प्रसङ्गः एतादृशप्रसङ्गः आगतो वा न वा दीपाजी अकच् प्रत्ययस्य एवम् एवञ्च एषु अत्र तावत् अच्परत्वेन अस्ति इति हेतोः प्रकृते अपि लोपः स्यात् तत्तु नेष्यते अतः हलि इति ग्रहणमपि कर्तव्यम् इति कृत्वा सर्वेषां पदानां सार्थक्यं प्रदर्शितमस्माभिः एवम् अनन्तरं सूत्रमस्ति सोचि लोपे चेत् पादपूरणं सोचि इति अस्ति किल अत्र किं क्रियते नाम एषु अत्र इत्यत्र प्रक्रिया वक्तव्या वा भवद्भिः ज्ञायते खलु एषस्सु अत्र इति वर्तते सशुरो रुहिति रुत्वम् अनन्तरम् उत्वम् आद्गुणः इति ओकारः अनन्तरम् एङ्गः पदान्तादति इति भवति एषोऽत्र इति तत्र एतत् तदोः अवयवस्य सोः इति न व्याख्यातम् इति उक्तं तत्र एकः अंशः अवशिष्टः एतत् तदोः अवयवस्य सुप्रत्ययस्य इति यद्यपि इदानीं प्रक्रियाकथनवेलायाम् एतत् सम्बद्धतया यद्वर्तते इति मया उक्तं परन्तु एतत् तदोः अवयवस्य सु इत्यस्य तु न व्याख्यातं कुतः सोः परत्वेन विहितस्य प्रातिपदिक अवयवत्वाभावात् कारणं किम् इत्युक्ते एतत् शब्दस्य अथवा तच्छब्दस्य अवयवः अयं न भवति किल प्रातिपदिकस्य अवयवः न भवति अतः एतत् शब्दात् विहितः सु तच्छब्दात् विहितः यः सु
तस्य इति एवम् इति अस्ति। अतः एतत् तद्भ्यां परस्य सोः इत्यपि न भवति। एतत् तदोः इति षष्ठी तत्र विरुध्यते इति कारणात् एतत् तद्भ्यां विहितस्य इति व्याख्याने परमेश ददाति इत्यत्र बहुत्र नाम एतादृशरीत्या वर्तते। तर्हि एतत् तद्भ्यां विहितस्य इति व्याख्याने परम एष ददाति परमास ददाति इत्यत्र अव्याप्ति स्यात्। तत्र सोः समासाद् विहितत्वेन एतत् तद्भ्यां विहितत्वाभावात् अतः तादृशरीत्या अनुक्त्वा कथम् उक्तम् अस्माभिः आदौ एतत्तदोः इत्यत्र एतत्तदोः सकारस्य इत्युक्तम् नाम सम्बन्धमात्रम् उक्तम् अस्माभिः। तस्माद् विहितस्य तस्य अवयवस्य इत्यादिकं नैव उक्तम्। एतत्तदोः सम्बन्धि नाम सम्बद्धः सकारः तावदेव एवम् इति प्रतिपादितम्। अनन्तरं सोचि लोपे चेत् पादपूरणं सकारस्य लोपः अचिपरे एवं सकारस्य लोपः अचिपरे कदा पादपूर्णं कर्तव्यं चेत् इति श्लोकादिषु पादपूर्णमत्र श्लोकपादः गृह्यते इत्यर्थः। सस् इत्येतस्य तद्लिखति सस् इत्येतस्य सोर्लोपः स्याद् अचि पादश्चेल्लोपे सत्येव पूर्येत। किमित्युक्ते सस् इति वर्तते नाम तत्शब्दस्य सः इति शब्दः भवति खलु। तत्र सस् इत्येतस्य सोर्लोपः स्यात्। एतस्य यः सुप्रत्ययः कृतः एतत् सम्बन्धी यः सु तत्र सकारः तस्य लोपः स्यात् अचिपरे कदा पादश्चेत् लोपे सत्येव पूर्येत। तत्र पादपूर्तिः लोपे सत्येव भवेत् तदानीं। यदि तद्विनापि यदि पादपूर्तिः जायते चेत् तदानीं न कर्तव्यम् इत्यर्थः। एवं यथा सेमाम् अविद्धि प्रवृत्तिं य ईशिषे इह ऋक्पादेव गृह्यते इति वामनः। तत्र श्लोकपादः इति वस्तुतः कविभिः तत्र बहुत्र एतादृशप्रयोगः क्रियते। श्लोकपादः सामान्यतया ग्राह्यः, ऋक्पाद एव इति वामनेन उच्यते इति। परन्तु तथा उच्यते चेत् अत्र किमुच्यते इत्युक्ते अविशेषात् श्लोकपादोऽपि इति अपरे अन्येषां मतं। तेन सैष दाशरथी रामः इत्यादि व्याख्यातं भवति इति। अतः पादशब्देन ऋक्पादो वा भवतु श्लोकपादो वा भवतु यथा प्रयोगम् अस्माभिः ग्राह्यम् इति। यथा सेमां विद्धि प्रभृतिम् इति अस्ति। एवं तत्र सेमां विद्धि प्रवृत्तिम् इत्यत्र स इमाम् इति वर्तते। तमसस्सि इति वर्तते, इमाम् इति अस्ति किल। तत्र इदानीं सः इमाम् इति वस्तुतः तथा वक्तव्यं, परन्तु स इमाम् इति तत्र गुणः कृतः, पादपूर्तिः कर्तव्या। सेमां विद्धि प्रवृत्तिं य ईशिषे इति एतादृशरीत्या। इह ऋक्पादेव गृह्यते इति वामनस्य अभिप्रायः आसीत्। अनन्तरम् अविशेषात् श्लोकपादोऽपि यत्र गृह्यते इति अन्येषां मतं। तेन सैष दाशरथी रामः। पश्यन्तु, सैष स एषः दाशरथी रामः इति। इदानीं स एष दाशरथी रामः 9 अक्षराणि जातानि। तर्हि अनुष्टुप् छन्दसि 8 एव खलु भवेयुः एकस्मिन् पादे। तर्हि स एष दाशरथी रामः इति 9 भवन्ति। तस्मात् स एष इत्यत्र सैष इति क्रियते। यद्यपि स इत्यत्र लोपः कृतः इदानीं क्रियते, कृत्वा नाम पूर्वसूत्रेण तत्र लोपः न वक्तव्यः। स एष इत्यत्र तत्र किम् उक्तं, हलि एव लोपः इति। अतः स एष इत्यत्र तेन लोपः न वक्तव्यः। सः एषः इति अस्ति, अनेन तत्र लोपम् उक्त्वा प्रकृते पादपूर्तिः वर्तते। 8 अक्षराणि। इदानीं सैष दाशरथी रामः इति 8 अक्षराणि अनुष्टुप् छन्दसि। पादपूर्तिः भवति इति कृत्वा अत्र लोपः वक्तव्यः अचिपरे। लोपे चेद् इति किं, सः कथयति लोपे चेद् इति किं नाम तत्र उक्तं खलु सस् इत्येतस्य सोर्लोपः स्यात् अचि पादश्चेत् लोपे सत्येव पूर्येत। पादश्चेत् लोपे सत्येव पूर्यते इति लोपे चेत् इति किं नाम सूत्रे तथैव उक्तं खलु सोचि लोपे चेत्
इत्युक्ते किम् इत्युक्ते स ईत् क्षेति स एवम् उक्त्वा लोपे सत्येव पादस्य पूर्तिः भवति चेत् नाम इदानीं स एवम् उक्त्वा स एवमुक्त्वा स्थलेषु लोपस्य अपेक्षा नास्ति नाम तत्र पादपूर्तिः अस्ति चेत् लोपः अन्यथा इति तस्मात् स ईत् क्षेति स एवमुक्त्वा इत्यादिकं तत्र उक्तं सत्येव इति अवधारणं लोपश्चेत् सत्येव पूर्यते इति अवधारणं निश्चयः किमर्थम् उच्यते इत्युक्ते स्यच्छन्दसि बहुलम् इति पूर्वसूत्रात् बहुलग्रहणानुवृत्त्या लभ्यते तेन इह न सोऽहम् आजन्मशुद्धानाम् इति वर्तते प्रयोगः तस्मात् सोऽहम् आजन्मशुद्धानाम् इत्यत्र लोपः नास्ति अच्परकत्वेन अस्ति परन्तु अवधारणात् इति बहुलग्रहणात् क्वचित् न भवति इत्यपि उच्यते इति स्वादिसन्धिप्रकरणम् एकवारम् इदानीं भवतां कृते पीपीटी द्वारा इदं प्रदर्शयामि ऋक्पाद नाम मन्त्रादिकं भवति खलु वेदेषु एकपदारिक् एक तादृशरीत्या एकं वाक्यम् ऋक्पादः उच्यते भोः। तत्र एकं वाक्यं ऋक् इति उच्यते भोः। एकं वाक्यमिति अस्ति एकं पदम् अपि कदा कुत्रचित् वर्तते एकपदारिक् पदारिक् इत्यादिषु आमामाम् इति एकं ऋक् अस्ति किल तत् इति एवं एकपदारिक् इति व्यवहारः अस्ति किल एकैकपञ्चाशतेषु एकं वाक्यं ऋक् इति उच्यते एकैकं वाक्यम् एवम् एवम् तर्हि इदानीं मनस्सु विप्रतिषेधे परं कार्यमिति सूत्रं लिखामि प्रतिषेधे परं कार्यम् इति एवं तत्र विप्रतिषेधशब्दस्य अर्थः भवति तुल्यबलविरोधः प्रतिषेध तुल्यबल विरोधः इति तत्र पश्यन्तु इदानीं परम् इत्युक्ते अत्र अष्टाध्यायी पाठे यत् परत्वमस्ति तद् ग्राह्यम् इति वर्तते तर्हि इदानीं पश्यन्तु मनस्सु रथः अस्याम् अवस्थायां ससजुषो रुः वर्तते तेन मन नाम ऋत्वं भवति तस्य रेफः अत्र अनन्तरं रथ इति वर्तते इदानीं तावदत्र प्राप्नोति इत्युक्ते अशिच इदं भवति 61114 अनन्तरं रोरि इदं भवति 8 किमत्र कर्तव्यम् इत्युक्ते अशिच इत्यस्य अवकाशः सर्वत्रापि अशिष इत्यस्य अवकाशः शिवो वन्द्यः शिवो वन्द्यः इत्यत्र पश्यन्तु अशिच इति यदा शिवस् वन्द्यः शिवर् वन्द्यः इदानीं तत्र अत्र रोति इति न प्राप्नोति किल अत्र साक्षात् अत्र
उत्वं क्रियते अनन्तरं शिवो वन्द्यः इति रूपं जायते तर्हि शिवो वन्द्यः इत्यत्र अस्य अवकाशः रोरि रोरि इत्यस्य तत्र पुनर्रमते पुनर्रमते इति अत्र तावत् अयं रुस्थानिकः नास्ति रेफः तस्मात् हसि च इति न प्राप्नोति रु इत्यस्य रु इति रुत्वमनुद्य उत्वं विधीयते किल अतः इयं तु तत्र तथा नास्ति इति कारणात् अत्र रोरि इत्यनेन लोपः भवति अनन्तरं दीर्घः ढ्रलोपे पूर्वस्य दीर्घोण इति पुनरमते इति रूपं जायते तर्हि पुनर्रमते इत्यत्र अनयोः सूत्रयोः एकत्र लक्ष्ये नरु रथ इत्यत्र युगपत् प्राप्तो युगपत् प्राप्तौ विप्रतिषेध सूत्रेण प्रतिषेध सूत्रेण परस्य कार्यम् इत्युक्ते रोरि इति स्यात् रोरि इति स्यात् परन्तु तस्य नैपादिकत्वात् पूर्वत्र असिद्धमिति असिद्धत्वात् हसि च इति उत्तमेव तर्हि मन ऋ रथ इत्यवस्थायां हसि च इति क्रियते हसि च इति क्रियते चेत् ततः अद्गुणः हसि च इति क्रियते चेत् म न उ रथ इति वर्तते अद्गुणः अनन्तरं मनोरथ इति सिद्ध्यति इति जातं तत्र देवदत्तहन्तृहतन्यायस्य प्रसङ्गः मया सूचित एव अनन्तरं सूत्रमस्ति एतत्तदो एतत् तदोः सुलोपो को रमै समासे अलि अनै समासे अलि इति वर्तते सूत्रम् अतः एतत्तदोः यः सुः तस्य लोपः स्यात् अकः नाम अककारस्य नाम अककारस्य एतत् शब्दस्य अककारस्य तत् शब्दस्य लोपः भवति अनै समासे भवति हलिपरकत्वेन इति यथा तत्र एषस् विष्णु इति वर्तते अत्र एतत् शब्दात् एषस् सम्पद्यते आदौ तर्हि एतत् शब्दात् इदं जातम् अनन्तरं सकारस्य लोपः इदानीं वक्तव्यः एषस् विष्णु इत्यत्र एवं यतोहि अकः इत्युक्ते अककारकः अयं वर्तते कच् प्रत्ययः मध्ये नास्ति हल् वर्णः इत्युक्ते विष्णु इत्यत्र वकारः वर्तते एवम्
इत्यादिकं सर्वमत्र युज्यते। तस्मात् एष विष्णुः सिद्ध्यति। सः शिवः इति वर्तते। सस्सु शिवः तच्छब्दादीनं तत्रापि तच्छब्दः वर्तते। ककारकः तच्छब्दः। अनन्तरं हल्परकत्वेन अनैः समासे वर्तते इति कारणात् स शिवः इति रूपं सिद्ध्यति। अकोः इति किम् इति पृष्टम्। अकोः इति किम्? अकोः इत्यत्र अस्माभिः कथं व्याख्यातम्? अविद्यमानः ककारः ययोः तौ अकौ तयोः अकोः। अकोः इत्युक्ते अककारयोः। ककारः इत्युच्यते तस्मात् अकोः। नाम यत्र ककारः न विहितः इत्युक्ते तादृशं कुत्र लभ्यते इत्युक्ते एष कः रुद्रः, एष कस्य रुद्रः इति एवं वर्तते। तत्र अयम् एतत् शब्दः एव वर्तते। अनन्तरम् अनैः समासः एव वर्तते। हल् वर्णः परत्वेन अस्ति, सर्वमस्ति, परन्तु अयं ककारेण युक्तः वर्तते। अककारः अत्र तु विद्यमानः ककारः अस्य भवति। एवम् अतः एषः शूद्रः इत्यत्र अस्य ऋत्वं ऋत्वस्य उत्वम् अनन्तरं गुणः आद्गुणः इति। तेन एषको रुद्रः इति सम्पद्यते। एवमेव सको रुद्रः इत्यादि उदाहरणमपि तत्र तच्छब्दस्य वक्तुं शक्यते। एवं सको रुद्रः तच्छब्दस्य उदाहरणमिदम्। अनन्तरम् अनैः समासे इति किं? तत्र अनैः समासे इत्युक्ते असः शिवः इति वर्तते। तर्हि असः शिवः न सः असः, तर्हि असस्सु शिवः इत्यवस्थायां उत्तमुच्यते। नैः समासः वर्तते किल? नैः समासः अत्र वर्तते। न सः असः इति कृत्वा प्रकृते उत्तमं भवति। शिवः द्वितीयं तावत् एवमस्ति। अनन्तरं हलि किम् इति प्रश्नः कृतः। हलि किम् इत्युक्ते येषु अत्र येषु अत्र इति अत्र कथमस्ति इत्युक्ते येषस्सु अत्र पश्यन्तु, अयम् अककारकः एतत् शब्दः वर्तते। एवम् अनैः समासः वर्तते। सर्वमस्ति, परन्तु परत्वेन अत्र हल् नास्ति। अतः अत्र येषु अत्र इत्यत्र आदौ तस्य ऋत्वं ऋत्वस्य उत्वं गुणः आद्गुणः इति। अनन्तरं एङ्गः पदान्तादति पूर्वरूपम्।
रूपं भवति तेन एषोऽत्र इति सम्पद्यते। एतत् सर्वं जातं, ततः अन्तिमं सूत्रमासीत् सोति लोपे चेत् पादपूरणम् इति उक्तम्। तत्र पादशब्देन प्रकृते ऋक्पादः ग्राह्यो वा अथवा श्लोकपादो वा इति उभयता तत्र उचितम्। उभयमपि नाम सस् इत्येतस्य तस्य लोपः भवति अचिपरे इत्यादिकं तत्र व्याख्यातं। तत्र ऋक्पाद एव गृह्यते इति वामनेन उक्तम्। अन्ये तु श्लोकपादोऽपि गृह्यते। तेन इदानीं तत्र पश्यन्तु, सेमां विड्ढि इति वर्तते। सेमाम विड्ढि प्रवृत्तिं सेमाम विड्ढि सेमाम विड्ढि प्रभृति इति इत्यादिषु अत्र कथमस्ति इत्युक्ते स नाम सस् इमाम् एवमस्ति। अत्र तावत् पादपूर्तिः कर्तव्या इति हेतोः सकारस्य लोपः उच्यते। एवं तर्हि सकारस्य लोपः उच्यते चेत् स इमाम्, अतः लोपमात्रेण तत्र सिद्ध्यति इति नास्ति किल पूर्तिः। अतः इदानीं गुणः कर्तव्यः, ताद्गुणः इति सेमाम् इति जायते। अनन्तरं श्लोकपाद इत्युक्ते सैष दाशरथी राम। सैष दाशरथी राम इत्यत्र पश्यन्तु, 1 2 3 4 5 6 7 8 अष्टवर्णाः तत्र अनुष्टुप् छन्दसि भवन्ति। तत्र कथमस्ति इत्युक्ते स सस् एष इति वर्तते। एवं तर्हि सस एष इत्यस्ति। इदानीं यदि एवं क्रियते इति मन्यतां, स एषः दाशरथी राम इत्युक्ते 9 अक्षराणि भवन्ति। 1 2 3 4 5 6 7 8 9। तर्हि छन्दोभङ्गः इति कृत्वा अस्य लोपः क्रियते। तर्हि लोपात् परमपि तथैव किल, अतः किं क्रियते, सन्धिरपि क्रियते। एवं सस् एष स एष अनन्तरं वृद्धिः क्रियते सैष। अनन्तरमत्र पादपूर्तिः अपेक्षते चेदेव तत्र लोपः इत्युक्तम् अवधारणं। तर्हि इदानीं पश्यन्तु, स ईक्षेति इत्यादिकं तत्र अस्ति। स ईक्षेति, स एवम् उक्त्वा इत्यादिषु अत्र पादपूर्तिः अनपेक्षिता। नाम तत्र तस्मात् तत्र वृद्धिः कार्या इति नास्ति। एवमेव सैत्क्षेति इत्यत्र सेत्क्षेति इति न क्रियते, यतोहि तत्र पादपूर्तिः इदानीं तत्र नास्ति। तस्मात् अत्र अनेन लोपः न क्रियते। सामान्यतया ऋत्वं यत्वम् इत्यादिकं कृत्वा यकारस्य लोपः उच्यते इति। एवम् अनन्तरं बहुलम् इति अनुवर्तते। तत्र षष्छन्दसि बहुलम् इति पूर्वसूत्रग्रहणात् बहुलग्रहणानुवृत्त्या तत्र इदं लभ्यते। तेन कुत्रचित् न भवति। तत् कुत्र इत्युक्ते
पादश्चेत् लोपः इति अस्ति किल सत्येव सत्येव पूर्यते पादश्चेत् पादः पादपूर्तिः लोपे सत्येव भवेत् भवेदिति अवधारणार्थः वर्तते अत्र तेन अत्र पादपूर्तेः अपेक्षा नास्ति इति कारणात् अनया रीत्या गच्छति तत्र बहुलग्रहणादिति तेन किं भवति सोऽहमाजन्म शुद्धानां सोऽहम् आजन्म शुद्धानां इति वर्तते अत्र सस् अहमिति अस्ति तर्हि अत्र पश्यन्तु अच्परत्वेन वर्तते परन्तु पादपूर्तिः इत्यादिकं तत्र उक्तं किल पादपूर्तिः लोपे सत्येव भवेत् तर्हि अत्र पादपूर्तिः सामान्यतया जायमाना वर्तते कथम् इत्युक्ते 1 2 3 4 5 6 7 8 जातम् अतः अत्र सस् अहम् इत्यत्र तु किं क्रियते ऋत्वम् उत्वम् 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 अनन्तरं गुणः अनन्तरं पूर्वरूपम् एव किल इति कृत्वा सोऽहमाजन्म शुद्धानाम् इति कृत्वा किं जातम् इति आदिसन्धिप्रकरणं हरि ओं तत्सत् कृष्णार्पणमस्तु वेङ्कटेशार्पणमस्तु स्पष्टं ज्ञातं किल सर्वम् अवगतं भोः एवम् अतः अनया रीत्या अस्माकं एप्रिल् मासे अस्माभिः 12 दिनाङ्के आरब्धमिति मन्ये ततः इदानीम् एषा कक्षा अत्र